सम्प्राप्तः मधुरां दिन अर्धविगमे तत्र अन्तः अस्मिन् अन्तरस्मिन् वसन् आरामे विहित असनः सखिजनैः यादः पुरीम् ईक्षितुं सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहितासन सखिजनैर्याद पुरीम् ईक्षितुं प्रापः राजपदं चिरश्रुतिधृत व्यालोककौतूहल स्त्रीपुंस उद्यत अगण्य पुण्यनिगळैः आगृह्यमाणः नु किम् प्रापो राजपदं चिरश्रुतिधृत व्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिगळैरागृह्यमाणो नु किम् सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहितासन सखिजनैर्याद पुरीमीक्षितुं प्रापो राजपदं चिरश्रुतिधृत व्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिगळैरागृह्यमाणो नु किम् त्वद् पादद्युतिवत् स रागसुभगाः त्वद् मूर्तिवद् योषितः त्वत्पादद्युतिवत् स रागसुभगास्त्वन्मूर्तिवत् योषिता सम्प्राप्तः विलसद् पयोदर रुजः लोलाः भवद् दृष्टिवद् सम्प्राप्ता विलसत्पयोदररुजो लोला भवदृष्टिवत् हारिण्यः त्वद् उरस्थलीवद् अयि ते मन्दस्मितप्रौढिवद् हारिण्यस्त्वदुरस्थलीवदयि ते मन्दस्मितप्रौढिवत् नैर्मल्य उल्लसितः खजौग रुजिवद् राजद् कलाप आश्रिताः नैर्मल्योल्लसिता खजौगरुजिवत् राजत् कलापाश्रिता त्वत्पादद्युतिवत् स रागसुभगास्त्वन्मूर्तिवत् योषिता सम्प्राप्ता विलसत्पयोदररुजो लोला भवदृष्टिवत् हारिण्यस्तदुरस्थलीवदयि ते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिता खजौगरुजिवत् राजत् कलापाश्रिता तासाम् आकलयन् अभाङ्गवलनैः मोदं प्रहर्षाल्बुद व्यालोलेषु जनेषु तत्र रजगं कञ्चिद् पडीं प्रार्थयन् तासामाकलयन् अभाङ्गवलनैर्मोदं प्रहर्षाल्बुद व्यालोलेषु जनेषु तत्र रजगं कञ्चित् पडीं प्रार्थयन् कः ते कस्ते दास्यति राजकीयवसनं याहि इति तेन उदितः सद्यः तस्य करेण शीर्षम् आहृतः
अहृदाः सः अभि आब पुण्यां गतिं कस्ते दास्यति राजकीयवसनं याहीति तेनोदित सद्यस्तस्य करेण शीर्षमहृदाः सोऽप्याब पुण्यां गतिं सः अभि आब पुण्यां गतिं तासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षाल्बुध व्यालोलेषु जनेषु तत्र रजगं कञ्चित्पडिं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदित सद्यस्तस्य करेण शीर्षमहृदा सोऽप्याब पुण्यां गतिम् भूयः वायगम् एकम् आयतमधिं भूयो वायगमेकमायतमधिं तोषेण वेषे उचितं तोषेण वेषोजितं दाश्वांसं स्वपदं निनेद सुहृदं कः वेद जीवात्मनां दाश्वांसं स्वपदं निनेद सुहृदं को वेद जीवात्मनां मालाभिः स्तबगैः स्तवैः अभि पुनः मालाकृता मानितः मालाभिस्तबगैस्तवैरभि पुनर्मालाकृता मानिता भक्तिं तेन वृदां दिदेश इद दिदेशिद परां लक्ष्मीः च लक्ष्मीं च लक्ष्मीपदे भक्तिं तेन वृदां दिदेशिद परां लक्ष्मीं च लक्ष्मीपदे भूयो वायगमेकमायतमधिं तोषेण वेषोजितं दाश्वांसं स्वपदं निनेद सुहृदं को वेद जीवात्मनां मालाभिस्तबगैस्तवैरभि पुनर्मालाकृता मानितो भक्तिं तेन वृदां दिदेशिद परां लक्ष्मीं च लक्ष्मीपदे कुब्जाम् अब्जविलोचनाम् अभि पुनः दृष्ट्वा अङ्गरागे तया दत्ते साधु किल अङ्गरागम् अददाः तस्याः महान्तं हृदि कुब्जामब्जविलोचनां पदि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्या महान्तं हृदि चित्तस्तां गृजताम् अद प्रदयितुं गात्रे अभि तस्याः स्फुटं गृह्णन् मञ्जुकरेण ताम् उदनयः तावद् जगद् सुन्दरीं चित्तस्तां गृजुदामद प्रदयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण ताम् उदनय तावज्जगत्सुन्दरीं कुब्जामब्जविलोचनां पदि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्या महान्तं हृदि चित्तस्तां गृजुदामद प्रदयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरीं तावद् निश्चित वैभवः तव विभो तावन्निश्चित वैभवास्तव विभो
न अत्यन्तपापाः जनाः न अत्यन्तपापा जना यद् किञ्चित् ददते स्म शक्ति अनुगुणं यत्किञ्चित् ददते स्म शक्ति अनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबन्धाञ्जलिः गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबन्धाञ्जलिर्न अधिष्ठं बदः यादः अद्य विपुलाम् आर्तिं व्रजामि प्रभो न अधिष्ठं बदः यदोद्य विपुला आर्तिं व्रजामि प्रभो तावन्निश्चितवैभवास्तव विभो न अत्यन्तपापा जना यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबन्धाञ्जलिर्न अधिष्ठं बदः यदोद्य विपुलाम् आर्तिं व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन् आलेपदात्र्या तया भगवन्नालेपदात्र्या तया दूराद् कातरया निरीक्षितगतिः त्वं प्राविशः गोपुरं निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोष अनुमिद त्वद् अगम महाहर्षोललद् देवगी आघोषानुमिद त्वद् अगम महाहर्षोललद् देवगी वक्षोज प्रगलद् पयोरसमिषाद् त्वद् कीर्तिः अन्तर्गता वक्षोज प्रगलत् पयोरसमिषाद् त्वत्कीर्तिरन्तर्गता एष्यामीति विमुक्तयापि भगवन्नालेपदात्र्या तया दूरात् कातरया निरीक्षितगते त्वं प्राविशो गोपुरम् आघोषानुमिद त्वदगममहाहर्षोल्ललद्देवगी वक्षोज प्रगलत् पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टः नगरीं महोत्सववतीं कोदण्डशालां व्रजन् आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसा नु पुरुषैः दूरेण दत्तान्तरः माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरा स्रग्भिः भूषितम् अर्चितम् स्रग्भिर्भूषितमर्चितं वरधनुः मा इति वादात् पुरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरा प्रागृह्णाः समरोपयः समर उपायः किल समाक्राक्षीः अबाङ्क्षीः अपि प्रागृह्णा समरोपय किल समाक्राक्षीरबाङ्क्षीरपि आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन्
माधुर्येण नु तेजसा नु पुरुषैर्दूरेण दत्तान्दर स्रग्भिर्भूषितमर्चितं वरदनोर्मामेदिवादात् पुर प्रागृह्णा समरोभय किल समाक्राक्षीरभाङ्क्षीरभिः श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः च चापध्वंस महाध्वनिः तव विभो देवान् अरोमाञ्जयत् श्वकंसक्षपणोत्सवस्य पुरद प्रारम्भतूर्योपम चापध्वंस महाध्वनिस्तव विभो देवान् अरोमाञ्जयत् कंसस्य अपि च वेबधुः तद् उदितः कोदण्ड गण्डद्वयी चण्डाभ्याहद रक्षिपूरुषरवैः उत्कूलितः अभूत् त्वया कंसस्यापि च वेबधुस्तदुदित कोदण्डगण्डद्वयी चण्डाभ्याहद रक्षिपूरुषरवैरुत्कूलितो भूत्वया श्वकंसक्षपणोत्सवस्य पुरद प्रारम्भतूर्योपम चापध्वंस महाध्वनिस्तव विभो देवान् अरोमाञ्जयत् कंसस्यापि च वेबधुस्तदुदित कोदण्डगण्डद्वयी चण्डाभ्याहद रक्षिपूरुषरवैरुत्कूलितो भूत्वया शिष्टैः दुष्टजनैः च दृष्टमहिमा प्रीत्या च भीत्या ततः शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या तथा सम्भाष्यन् पुरसम्पदं प्रविचरन् सायं गतः वाटिकां सम्भाष्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं गेदं वदन् प्रस्वभन् श्रीदाम्ना सह राधिका विरहजं गेदं वदन् प्रस्वभन् आनन्दन् अवतारकार्यघटनाद् वादेश संरक्ष माम् आनन्दन् अवतारकार्यघटनाद् वादेश संरक्ष माम् शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या तद सम्भाष्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम् श्रीदाम्ना सह राधिका विरहजं गेदन् वदन् प्रस्वभन् आनन्दन् अवतारकार्यघटनात् वादेश संरक्ष माम्।